बालमोदिनी कथा। भगवतः कार्ये हस्तक्षेपः। प्राचीनकाले कश्चन कृषिकः आसीत्। सः महादैवभक्तः। जनाः भावयन्ति स्म यत् सः यत् प्रार्थयते तत् सेत्स्यति एव इति। तस्य उभे पुत्र्यौ, ज्येष्ठा कृषिकाय दत्ता, कनिष्ठा च कुम्भकाराय। कदाचित् सः ज्येष्ठपुत्र्याः गृहं गतवान्। तदा पुत्री तम् उक्तवती, आबहुभ्यः दिनेभ्यः वृष्टिलक्षणं न दृश्यते। आकाशे मेघाः दृश्यन्ते, किन्तु वृष्टिः न भवति। जलाभावकारणतः सस्यानि शुष्कानि जायमानानि सन्ति। अतः भवान् अस्मन्निमित्तं प्रार्थयतु। उत्तमा वृष्टिः अचिरात् एव यदा भवेत् तदा करोतु इति। ततः सः कनिष्ठपुत्र्याः गृहं गतवान्। पितरं दृष्ट्वा सा महान्तं सन्तोषं प्राप्तवती। सा पितरं सत्कृत्य अवदत्, एतस्मिन् मासे 2,000 घटाः निर्मिताः सन्ति अस्माभिः। ते च इतोपि न शुष्काः। आकाशे तु मेघाः दृश्यन्ते। यदि एतस्मिन् सप्ताहे वृष्टिः भवेत् तर्हि घटाः शुष्काः न भवेयुः। तदा सति अस्माकं जीवनं दुर्भरं भवेत्। अतः भवान् एतस्मिन् मासे वृष्टिः यदा न भवेत् तदा भगवन्तं प्रार्थयतु कृपया इति। पुत्र्योः अपेक्षयोः परस्परविरोधः आसीत्। एतदवसरे किं करणीयम् इति सः कृषिकः न ज्ञातवान्। अतः सः समस्यापरिहाराय गुरोः समीपं गत्वा प्रवृत्तं सर्वं निवेद्य समस्यापरिहारस्य मार्गम् अपृच्छत्। तदा गुरुः अवदत्, प्रार्थना सर्वदा अपि स्वार्थरहिता भवेत्। लोकहितं मनसि निधाय प्रार्थना करणीया। तत्तस्य प्रारब्धकर्मणः आधारेण भगवान् फलं ददाति। प्रार्थना भवतः कार्यं, तत् भवान् श्रद्धया करोतु। फलदानं भगवतः कार्यं, तत् सः प्रारब्धकर्मानुगुणं करोति। भगवतः कार्ये हस्तक्षेपः न उचितः इति। एतस्मात् कृषिकस्य चिन्ता अपगता। सः निष्कल्मषबुद्ध्या लोकहिताय भगवन्तम् उद्दिश्य प्रार्थनां कृतवान्।